इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्तां प्रवाचकः पुनीतत्रिपाठी। आदौ मुख्यवार्ताः। गृहमन्त्री अमित शाहः गुजरात राज्यस्य गान्धीनगरे कलोले भारतस्य प्रथम तरल नैनो डी अमोनिया फॉस्फेट DAP संयन्त्रस्य उद्घाटनम् अकरोत्। रक्षामन्त्रिणा राजनाथ सिंहेन अद्य अरुणाचल प्रदेशस्य तवांग क्षेत्रे सैन्यबलस्य अग्रिमपङ्क्तौ सैन्यभटेन सह दशहरा पर्वम् अमानितम्। राष्ट्रिय स्वयंसेवक संघ प्रमुखः मोहन भागवतः अवदत् यत् मणिपुर हिंसायां सीमापारतः उग्रवादी तत्त्वानि सम्मिलितानि आसन्। फ्रांसस्य राष्ट्रपतिः इमैनुअल मैक्रोन इस्राएल यात्रायाम् अद्य तल अवीव सम्प्राप्तवान्। प्रधानमन्त्री बेंजामिन नेतन्याहू इत्यनेन सह मेलनं करिष्यति। अपि च चीनस्य हांगझो इत्यत्र एशियाई पैरा क्रीडायां भारतेन अधुना यावत् 10 स्वर्णं 12 रजतं 13 कांस्य पदकैः समेत्य 35 पदकानि विजितानि। अथ वार्ताः विस्तरेण। गृहमन्त्री अमित शाहः गुजरात राज्यस्य गान्धीनगरे कलोले भारतस्य प्रथम तरल नैनो डी अमोनिया फॉस्फेट DAP संयन्त्रस्य उद्घाटनम् अकरोत्। अत्रावसरे आकाशवाण्याः सह संवादे इफ्को इत्यस्य प्रमुखः दिलीप संहानी अवोचत् यत् इदं संयन्त्रं कृषकेभ्यः लाभकरं भविष्यति। अवसरेऽस्मिन् रसायन उर्वरक मन्त्री मनसुख माण्डविया अपि उपस्थितः आसीत्। श्री अमित शाहः अद्य गान्धीनगरस्य समीपे एव मानसायां SD कलास्थले अपि च VR वाणिज्य महाविद्यालये क्रीडा परिसरस्य आधारशिला स्थापितवान्। रक्षामन्त्रिणा राजनाथ सिंहेन अद्य अरुणाचल प्रदेशस्य तवांग क्षेत्रे सैन्यबलस्य अग्रिमपङ्क्तौ सैन्यभटेन सह दशहरा पर्वम् अमानितम्। अवसरेऽस्मिन् तेन शस्त्रपूजा अपि कृता। रक्षामन्त्रिणा अरुणाचल प्रदेशे सैन्यबलानाम् अग्रिमस्थात्राणां यात्रा कृता। सैन्यबलस्य सज्जायाः मूल्यांकनम् अपि कृतम्। तेन कठिनपरिस्थितौ सन्नद्ध सैन्यभटानां दृढभावानाम् अटल प्रतिबद्धताम् अदम्य शौर्यं प्रति सम्मानं प्रकटितम्। उक्तं च यत् देशं सशस्त्र सैन्यं प्रति गौरवम् अनुभवति। सम्पूर्णं राष्ट्रं तैः सह स्थितम् अस्ति। रक्षामन्त्रिणा सशस्त्र सैन्यवीराणां सत्य न्याययोः पर्वणः भावनायाः साक्ष्यं प्रतिपादितवान्। राष्ट्रिय स्वयंसेवक संघ प्रमुख मोहन भागवतः अवदत् यत् मणिपुर हिंसायां सीमापारतः उग्रवादी तत्त्वानि सम्मिलितानि आसन्। तेन प्रोक्तं यत् मोइती अथ कुकी समुदाययोः जनाः भूरि वर्षेभ्यः सहैव निवसन्तः सन्ति। अमुना अद्य नागपुरे वार्षिक दशहरा जनसभायाम् उक्तं यत् एतादृशस्थितौ सहसा हिंसा कथं भवितुं शक्यते। मोहन भागवतेन विपरीत परिस्थितौ हिंसा प्रभावित मणिपुरे संघस्य कार्यकर्तॄणां कार्यं प्रशंसितम्। फ्रांसस्य राष्ट्रपतिः इमैनुअल मैक्रोन इस्राएल यात्रायाम् अद्य तल अवीव सम्प्राप्तवान्। अक्टूबर मासस्य 7 दिनाङ्के फिलिस्तीनी आततायि हमास दलस्य भीषणाक्रमणानन्तरं संघर्षे श्री मैक्रोनः इस्राएलस्य साकम् एकात्मकता दर्शयितुं समागतः। हमासाक्रमणे 30 यावत् फ्रांस नागरिकैः सह 1400 यावत् जनाः मृत्युमुपगताः। श्री मैक्रोन इस्राएल देशस्य प्रधानमन्त्री बेंजामिन नेतन्याहू इत्यनेन सह अपि मेलनं करिष्यति। श्री मैक्रोनः प्रमुखरूपेण गजायां सहयोगी सामग्री सम्प्रापयितुं मानवीयाधारे संघर्ष विरामाय स्वमतं प्रस्तौति। इस्राएलस्य सीमावरोधनेन तत्र निवसन्तः 24 लक्षं यावत् जनाः जल खाद्य सामग्रीणां विद्युदापि अन्य आधारभूतवस्तूनाम् आपूर्ति संकटैः प्रभाविताः सन्ति। संस्कृत वार्तायाः संस्करणम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.com इत्यत्र
अथ न्यूज ऑन AIR चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। राष्ट्रम् अद्य विजयदशमी पर्व महतोल्लासेन आमानयति। अत्रावसरे राष्ट्रपतिः द्रौपदी मुर्मू, उपराष्ट्रपतिः जगदीप धनखडः, प्रधानमन्त्री नरेन्द्र मोदी च देशवासिभ्यः शुभकामनाः प्रदत्तवन्तः। निज सन्देशे राष्ट्रपतिः देशस्य समृद्धेभ्यः वञ्चितेभ्यः च जनेभ्यः परस्परं सुखपूर्वकं सौहार्दपूर्वं च निवसतुम् अध्यर्थितवती। BRO इति सीमपरिवहन संघटनेन सिक्किमे समाह्वान पूर्ण परिस्थितौ महत्वपूर्ण संपर्क मार्गः पुनरुद्घाट्य पुनरेकदा स्वीय अभूतपूर्व प्रतिबद्धता प्रदर्शिता। BRO इति संघटनेन ऋचु ग्रामं यावत् पुनः संपर्क स्थापनाय अनावरतं कार्यं कृतम्। अस्य मासस्य चतुर्थे दिने सहसा समागतेन जलाप्लवनेन मार्गाः क्षतिग्रस्तः अभवत्, येन 200 जनाः प्रभाविताः आसन्। बंगालस्य खात्याः उत्तरपश्चिमे निर्मिते चक्रवातः ह्यूमन् अतोपि तीव्रः अभवत्। ऋतुविज्ञान विभागेन उक्तं यत् बंगाल खात्याः पश्चिमोत्तरक्षेत्रयोः केन्द्रितः अयं चक्रवातः 18 किलोमीटर प्रति घंटा मितेन उत्तरपूर्व दिशि आगच्छति। गतरात्रौ 2:30 अयं चक्रवातः भीषणरूपं स्वीकरोत्। अत्रान्तरे अयं चक्रवातः बंगालस्य तटीयक्षेत्रे श्वः आगन्तुं शक्यते। जम्मूकश्मीरस्य किश्तवाड़ जनपदस्य मुख्यालये राष्ट्रव्यापी मेरी माटी मेरा देश इति अभियानस्य अन्तर्गतम् अमृतकलशयात्रायाः समापनावसरे एकतायाः अपि च देशभक्तेः विशेषप्रदर्शनं कृतम्। प्रशासनेन पञ्चप्रणं स्वीकृतम्। अमृतकलशयात्रा विभिन्नप्रखण्डेषु नगरे सम्भूय जनपदमुख्यालये समाप्ता। जम्मूकश्मीरे माता वैष्णोदेवी पवित्र यात्रा 80 लाख संख्यां प्राप्ता। अस्माकम् आकाशवाण्याः जम्मू स्थितेन वार्ताहरेण संसूचितं यत् अस्मिन् वर्षे यात्रिणां संख्या 10 वर्षानन्तरं 10 लक्षमिता भवितुं शक्यते। विगतेषु 10 दिवसेषु 4 लक्षं यावत् भक्ताः मातुः दर्शनं विहितवन्तः। चीनस्य हांगझौ इत्यत्र एशियाई पैरा क्रीडायां भारतेन अधुना यावत् 10 स्वर्णं, 12 रजतं, 13 कांस्यपदकैः समेत्य 35 पदकानि विजितानि। पुरुषाणां डिस्कस् प्रक्षेपणे नवीनानि पदकानि संगृहीतानि। 3 पदकानां संगृहीता नीरज यादवेन स्वर्णं, योगेश कथुरिया इत्यनेन रजतं, मुथुराजा इत्यनेन कांस्यपदकं च स्वीकृतम्। अशोकेन पुरुषाणां 65 किलोग्राम भारोत्तोलन प्रतिस्पर्धायां कांस्यपदकं विजितम्। सरथ मकनहल्ली शंकरप्पा इत्यनेन पुरुषाणां 5000 परिमितं यावत् T13 स्पर्धायां स्वर्णपदकं प्राप्तम्। रवि रंगोलिना पुरुषाणां F40 गोलक प्रक्षेपण स्पर्धायां 9.29 परिमितं यावत् प्रक्षेपणेन रजत पदकं विजितम्। रुद्रांश खंडेलवालेन पुरुषाणां 10 परिमितं एयर पिस्टल SH1 स्पर्धायां रजत पदकं, मनीष नरवालेन अस्मिन् एव स्पर्धायां कांस्य पदकं स्वीकृतम्। संस्कृतवार्तायाः संस्करणम् इदानीम् आकाशवाण्याः अन्तर्जालपटले अपि च चलदूरभाषीय तन्त्रांशे अपि प्रसार्यते इति वार्ताः।